ॐ अचिन्त्यव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। ओम सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुचरण कमलेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। ओम श्री राम जय जय राम श्री राम जय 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 राम श्री राम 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 जय जय राम। अयि भो मित्राणि, सूर्य सिद्धान्तस्य मध्यमाधिकारं पठित्वा वयं स्पष्टाधिकारे चलामः। स्पष्टाधिकारे आदिम पंचश्लोकाः हयसन्दिने अस्माभिः पठिताः। तत्र सारत्वेन एकवारं वदामि। तत्र पंचश्लोकेषु प्रथमे श्लोके यदुक्तं तद्वर्तते अदिश्यरूपाणि अदिश्यरूपाः ये वर्तन्ते ते अस्मान् प्रभावयति। ये अदिश्यरूपाः वर्तन्ते तेषां प्रभावः अस्मासु भवति। अस्मासु नाम ग्रहेषु भवति। ग्रहाणां गति उत्पादकाः ये वर्तन्ते तर्ह्यः तेषां विषये हयसन्दिने अस्माभिः चर्चा कृता। तत्र ग्रहाणां द्विधा गति भवति। द्विधा गति नाम कोणात्मिका रेखात्मिका च। रेखात्मिका नाम योजनात्मिका गति अपि तस्य अपरनाम भवति। तर्हि वयं जानीमः समेषां ग्रहाणां योजनात्मका गति तु समानाः, परन्तु कोणात्मिका गति भिन्ना भिन्ना स्यात्। तेनैव कारणेन ग्रहाणां भगणकालः पृथक् पृथक् स्यात्। अयि भो मित्राणि, तत्र ग्रहाणां भगणकालः पृथक् पृथक् स्यात् इत्यत्र कारणं वर्तते ग्रहाणां कक्षाक्रमः। ग्रहाणां कक्षा यथा लघ्वी वर्तते तदानां कोणीय अंशात्मक भोगमानं न्यूनं भवति। परन्तु यत्र ग्रहाणां कक्षा दूरतमा वर्तते तत्र बृहदाकारी कक्षा, अतः भगणकालः पूरणकालः तर्हि अधिकं भवेत्। वस्तुतः अत्र ग्रहाणां भगणपूर्तिः यथा भवति, नक्षत्रेषु वा राशिषु सञ्चरणं यथा अस्माभिः कल्पितं गणितं, तद् यद् गणितं तद् पूर्वाभिमुखी गति द्वारा। ग्रहाणां प्रागतित्वं मध्यमाधिकारे अस्माभिः पठितं। पश्चाद्वजन्तोति जवान नक्षत्रैः सत्सङ्ग्राः जीवमेव समार्गाः। प्रागतित्वं मतस्तेषां भगणैः प्रत्यहङ्गति परिणामवशात् भिन्ना तद्वशात् वानि भुञ्जते इत्यनेन ग्रहाणां प्रागतित्वम् अस्माभिः साधितं। परन्तु अत्र उच्चस्य आधारेण उच्चः किं करोति, पातः किं करोति, अदिश्यरूपाः एते तर्ह्यः भवन्ति, ते किं कार्यं कुर्वन्ति
ग्रहाणां कीदृशी गतिम् उत्पाद्यति तद् विषये अत्र उपस्थाप्यते। तर्हि पूर्वापरां गति, पूर्वाभिमुखी गति या वर्तते ग्रहाणां, येन ग्रहाणां भगनपूर्तिः भवति, तत्र कारणं भवति शीघ्रोच्च मन्दोच्च नामक स्थानम्। तर्हि शीघ्रोच्च मन्दोच्च नामक स्थानेन एव ग्रहाः पूर्वाभिमुखीं गतिं कुर्वन्ति। तर्हि तेन किं जायते, अस्माभिः यद् मध्यमाधिकारे अहर्गण अनुपातेन साधिता ग्रहाः ये वर्तन्ते, तेषु ग्रहेषु कश्चन संस्कारः अपेक्षितः। स च कः संस्कारः, किमर्थं संस्कारः, तस्मिन् विषये उच्यते। यत्र अनुपातेन, मध्यमानुपातेन ग्रहस्य गत्या यत्र कुत्रापि ग्रहस्य स्थितिः स्यात्, ततः वास्तविक ग्रह अधिकं न्यूनं वा भवितुम् अर्हति। तर्हि यत्र अस्माभिः गणितद्वारा अहर्गण अनुपातेन यः ग्रह अस्माभिः साधितः, तस्य दर्शनम् आकाशे अस्माभिः क्रियते। यस्मिन् राश्यंश कलाविकलायां सूर्यादिग्रहाणां मध्यमा स्थितिः अस्माभिः साधिता, सा स्थितिः आकाशे दर्शनीया वेदद्वारा। यदि तत्र ग्रहस्य स्थानं लभ्यते चेत्, तदा यथा अस्माभिः मध्यम ग्रह साधितः, तद्वदेव तस्मिन् राश्यंश कलाविकलायामेव यदि ग्रहस्य दर्शनं भवति चेत्, तदा अस्माभिः उच्यते एतदेव स्पष्टग्रहः। तत्र तस्मिन् प्रसंगे स्पष्टग्रह मध्यम ग्रहयोः अभेदः इत्युक्ते, यदि उच्चतुल्य यदि मध्यम ग्रह भवति, उच्चतुल्य यदि मध्यम ग्रह भवति, तदा स्पष्टग्रह मध्यम ग्रहयोः अभेदः। परन्तु अयि भो मित्राणि, वेदाय कृते इतोपि एकं साधनम् अपेक्षितं। तद् साधनं वर्तते अयनांश। यतोहि अयनांश योजनेन स्पष्टग्रहेषु अयनांश यदा योज्यते, तदा सायं सूर्य यः भवति, तस्य दर्शनमेव वास्तविकं दर्शनं। वस्तुतः यदि आकाशे पश्यामः, स्पष्टग्रह इति मन्ये स्पष्टग्रह अस्माभिः साधितः। स्पष्टग्रह यस्मिन् राश्यंश कलाविकलायाम् अस्माभिः साधितः, तस्मिन् राश्यंश कलाविकलायां यदि आकाशे पश्यामः, तदा तत्र तस्य दर्शनं न भवति। ययि भो मित्राणि, तत्र तस्य दर्शनं न भवति यथा अस्माभिः स्पष्टग्रह साधितः। तर्हि तत्र अयनांशः यदि योज्यते चेत्, स्पष्टग्रहेषु स्पष्ट अयनांशः योज्यते चेत्, तदा सायनग्रहाः भवन्ति। ग्रहेषु स्पष्टग्रहेषु स्पष्ट अयनांशाः योज्यन्ते चेत्, तदा सायनग्रहाः भवन्ति। सायनग्रहाः एव वेदयोग्याः। वेदेन यदि पश्यामः चेत्, तदा आकाशे सायं सूर्यः, अस्माभिः गणितद्वारा सायं सूर्यः यत्र अस्माभिः साधितः, तत्रैव ग्रहस्य दर्शनं भवति। तत्रैव ग्रहस्य दर्शनं भवति। अर्थात् वेद प्रक्रियायाः कृते एकम् इतोपि साधनम् अपेक्षितं। तद् साधनं वर्तते अयनांश साधनं। तद्विषये अग्रे चर्चा भविष्यति। परन्तु अत्र सामान्यतया वच्मि, अत्र गणितद्वारा मध्यम अनुपातेन अस्माभिः मध्यम ग्रहस्य साधनं कृतं, सम्पादितं। मध्यम ग्रह यस्मिन् राश्यंश कलाविकलायाम् अस्ति, तत्र आकाशे पश्यामः, तर्हि आकाशे यत्र यावत् अन्तरं भवति मध्यम ग्रह वास्तविक ग्रहयोः, वास्तविक ग्रह कुत्र भवति, मध्यम ग्रह कुत्र भवति, मध्यम ग्रह वास्तविक मध्यम ग्रह कः भवति, गणितद्वारा अस्माभिः प्राप्तं तत्तु सत्यमेव। परन्तु आकाशे स्थिरतारकाः वर्तन्ते, भूसन्निकटे चन्द्रस्य कक्षा, एवमेव बुधस्य, एवमेव
शुक्रस्य एवमेव ऊर्ध्वोर्ध्वक्रमेण कक्षाः भवन्ति ग्रहाणां। तर्हि स्वस्वकक्षायां ग्रहाः भ्रमन्ति। तर्हि शनि ग्रहस्य पर्यन्तं बहु दूरे स्थिराणि नक्षत्राणि भवन्ति, अर्थात् स्थिरतारकाः भवन्ति। स्थिरतारकेषु स्थिरतारकेषु तारकाणां मेलनेन निश्चिता आकृतिः यदा अस्माभिः क्रियते तस्यैव संज्ञा भवति नक्षत्रम् इति। स्थिराणां तारकानां मेलनेन नक्षत्राणि भवन्ति। तर्हि नक्षत्राणां मेलनेन राशयः भवन्ति। अतः स्थिरतारकाः आधारभूताः राशीनां नक्षत्राणां भगणानां। तत्र तेषां सम्मुखे तारकानां स्थिरतारकानां सम्मुखे वा नक्षत्राणां सम्मुखे वा राशीनां सम्मुखे वा ग्रहः स्वस्वकक्षायां भ्रमन्ति। तदा किं 12 राशीनां भोगः 27 नक्षत्राणां भोगः इति अस्माभिः गण्यते गणितद्वारा यद् प्राप्तम्। तर्हि याः ये 12 राशयः अस्माभिः गणिताः वा 27 नक्षत्राणि यथा अस्माभिः गृहीतानि गणितानि, तदा तत्र किं किं कारणं तत्र गणितस्वविध्याय तथा अस्माभिः क्रियते। यतोहि नक्षत्राणाम् अंशात्मकं मानं 13 अंशाः 20 कलामिता नक्षत्रस्य मानम् अस्माभिः गणितद्वारा प्राप्यते। परन्तु वास्तविके तथा नास्ति। वास्तविके ज्येष्ठा नक्षत्रस्य 40 अंशात् अधिकं मानं भवति ययि भूमित्राणि आकाशे। परन्तु एकराशितः अपि 10 अंशात् अपि अधिकं मानं भवति ज्येष्ठा नक्षत्रस्य। तदा कथम एक नक्षत्रस्य 13 अंशाः 20 कलामिता मानम् अस्माभिः गणितं प्रत्येक नक्षत्रस्य। तदा कथम अनयोः साम्यता भवति। गणित स्वविध्याय केवल 13 अंशाः 20 कला अस्माभिः कल्पिताः गणिताः गणित योग्य नक्षत्रस्य मानम् अत्र अस्माभिः विहितम्। वास्तविक नक्षत्रस्य मानं तु ततः अधिकं न्यूनं वा भवितुम् अर्हति इति ध्यातव्यम्। अस्मिन् विषये अभयकात्यायन महोदयेन बहु सम्यक्तया नक्षत्र चिकित्सा ज्योतिषं नामक ग्रन्थः विरचितः। तेन सम्यक्तया सम्पादितं ग्रन्थं वर्तते। तद् दर्शनीयम् एतस्मिन् विषये। इतोपि नक्षत्र ज्ञानं नामक ग्रंथ वर्तते डॉक्टर उमेश पुरीना विरचितम्। डॉक्टर उमेश पुरी ज्ञानेश्वर तस्य विशिष्टा उपाधि वर्तते। तैः अपि सम्यक्ता नक्षत्र ज्ञान विषये एतस्मिन् विषये सम्यक्तया उक्तम्। इतोपि त्रिवेणी प्रसाद महोदयानामपि नक्षत्र विषये एकं पुस्तकं वर्तते, तदपि दर्शनीयम्। यतोहि यथा कल्पितं गणितं तद पृथक, वास्तविकं यद् वर्तते तद् पृथक। ज्येष्ठा नक्षत्रस्य ज्येष्ठा नाम किमर्थं? यतोहि सर्वाधिक बृहत्तमः तस्य आकृति हाइड्रा इति तस्य नाम उल्लेखः करते। हाइड्रा सर्पस्य आकृति भवति आकाशे। हाइड्रा इति तस्य साइंटिफिक नेम नाम ये अमेरिका देशे IAA इंटरनेशनल एस्ट्रोनॉमी एसोसिएशन या वर्तते, तेन यद् उद्घोषितम् 88 कॉन्सुलेशन वर्तन्ते। कॉन्सुलेशन नाम आकृतयः आकाशे वर्तन्ते। 88 पोस्चर इन स्काई ऑफ कॉन्सुलेशंस। आकाशे 88 आकृतयः आकाशे वर्तन्ते इति एतस्मिन् विषये इंटरनेशनल एस्ट्रोनॉमी एसोसिएशन उद्घोष्यते। नासा तः संबंधित संस्था वर्तते सा संस्था। परंतु सूर्य विज्ञप्ति चंद्र विज्ञप्ति नामक ग्रंथः एतस्मिन् विषये पृथक्तया वदति।
तत्र शताधिक आकृतयः आकाशे भवन्ति। तर्हि अत्र कारणं दर्शनस्य। अतः एतस्य प्रयोजनं किं प्रसङ्गेऽस्मिन् इति भवद्भिः कदाचित् चिन्त्यते। यतो हि यथा गणितद्वारा ज्ञायते तस्य दर्शनं यदि अस्माभिः आकाशे यद् वर्तते तेन सह क्रियते तत्र कनिष्ठता भवति, कलशता अनुभूयते। तर्हि आकाशस्य अध्ययनं पृथक्तया क्रियते, गणना योग्य यद अध्ययनं तद पृथक्तया क्रियते। अनिल जी वीडियो ऑन। आकाशस्य यद अध्ययनम् अस्माभिः क्रियते तद अध्ययनं पृथक्। कक्षायां मुखदर्शनात् कक्षायाम् आगच्छतु। यतो हि मध्ये मध्ये बाधता भवति। केवल माधव महोदयानां कृते केचन दिनानां कृते अवकाशः दीयते, यतो हि ते मार्गे सन्ति। अयि भो मित्राणि, अत्र कारणं किं वर्तते? अत्र कारणं वर्तते गणितयोग्य यद् नक्षत्रं तद् पृथक्, आकाशे यद् नक्षत्रम् अस्ति तद् पृथक्। अनयोः अन्तरं गणितयोग्य नक्षत्र, दर्शन योग्य नक्षत्र, अनयोः अन्तरमस्ति अंशकला विकलात्मक माने। अतः वेदे अपि सूक्ष्मा दृष्टिः अपेक्षिता। यथा त्रयोदशंशाः विंशति कला अस्माभिः गणिता, तावदेव नक्षत्रस्य मानं मत्वा एव आकाशस्य दर्शनं क्रियेत्। यतो हि कदाचित् अस्माभिः गण्यते अस्मिन् नक्षत्रे एतस्य स्थितिः, परन्तु वेदद्वारा अस्माभिः ज्ञायते अस्मिन् नक्षत्रे एतस्य स्थितिः नास्ति। अग्रिम नक्षत्रे वा पृष्ठे यद् नक्षत्रं वर्तते तस्मिन्नेव तस्य स्थितिः स्यात्। तदा तत्र क्लेशः अनुभूयते अस्माभिः। अतः आकाशस्य अपि सम्यक्तया ज्ञानं भवेत्। तस्य ज्ञानाय नक्षत्र ज्ञान अमरेशपुरीना विरचितं ग्रन्थं दर्शनीयं। त्रिवेणी प्रसादेन नक्षत्र विषयकं पुस्तकं लिखितं तदपि दर्शनीयम्। इतोपि अभय कात्यायन महोदयेन नक्षत्र ज्योतिषं नामक ग्रंथं पुस्तकं लिखितं संपादितं तदपि दर्शनीयम्। अतः वेदस्य आधारः कः? वेदस्य आधारः अस्ति त्रयोदशंशाः विंशतिकलातुल्य नक्षत्रस्य मानम् इति निश्चित्य एव गणना आकाशस्य भवितुमर्हति। यदि नक्षत्राणां स्थितिः यथा आकाशे दृश्यते तेन यदि अध्ययनं क्रियते तदा सत्यतायाः यथा अस्माभिः गणितयोग्यः यद् नक्षत्रमानं राशिमानम् अस्माभिः कल्पितं तस्य सत्यतायाः सापेक्षता कदापि न भवति। अयि भो मित्राणि, अत्र कारणं महत्वपूर्णं कारणं वर्तते। तथा किं कर्तव्यं? तदा त्रयोदशंशाः विंशतिकला एक नक्षत्रस्य मानं गृहीतव्यम्। यतो हि तस्य आधारेण एव ज्योतिषशास्त्रस्य सर्वेषां ग्रन्थानां सम्पादनं जातं। भगवता सूर्येण अपि तद्वत् एव उद्घोषितम्। अतः त्रयोदशंशाः विंशतिकला नक्षत्रस्य मानं, 30 अंशाः एक राशेः मानं तदेव गृहीतव्यम्। अतः मेषराशेः यदा आरम्भः भवति, अश्विन्यादितः यथा आरम्भः भवति तद् बिन्दु ततः 30 अंशं यदा पूर्यति तदा मेषराशेः पूर्तिं भवति। एवमेव अग्रिम राशेः वृषराशेः अपि 30 अंशाः, मिथुन राशेः प्रत्येक राशेः मानं भवति 30 अंशाः। प्रत्येक नक्षत्रस्य मानं त्रयोदश अंशाः विंशतिः। प्रत्येकस्मिन् राशौ सपाद
सपाद नक्षत्रद्वयं भवति। अत्र गणितयोग्य यद् मानं भवति तद् उपस्थापयामि। अतः अस्माभिः मध्यमग्रहाणां यद् साधनं कृतं तद् गणितयोग्यसाधनं। गणितयोग्यसाधनं गणितयोग्यसाधनं भवति। किमर्थं गणितयोग्यसाधनमेव अस्माभिः व्यवहारे प्रयुज्यते? यदि वास्तविकस्थितिः पृथक् स्यात्, वास्तविक स्थिति नक्षत्रस्य लघ्वी वा वृहदाकारी राशे अपि मानं ह्रस्वं वा बृहदाकारं भवति चेत् तदा किमर्थं तत्र एवं क्रियते? किमर्थं यथा दृश्यते तथा न गण्यते? तत्र क्लेशः अनुभूयमानं भवति। यतो अत्र पश्यन्तु, अत्र कश्चन अपि नक्षत्रस्य स्थितिः दृश्यते, एतदपि अन्य नक्षत्रस्य स्थितिः, परन्तु एवम् अस्ति। एवं पश्यन्तु, एवं अत्र पश्यन्तु, एतदपि नक्षत्रस्य आकृति, एतदपि आकृति एवम् अस्ति। तदा कुतः आरभ्य एतस्य आकृति, कुतः आरभ्य एतस्य आकृति एवम् आकाशे दृश्यमानं भवति। तथा गणिते क्लेशः अनुभूयमानम्। अतः अस्माकं मनीषिभिः भगवता सूर्येण वा सूर्यांशपुरुषेण यत् प्रबोधितं तत्र कारणं वर्तते। तर्हि गणिते क्लेशः तर्हि व्यवहारयोग्य यद् मानं अपेक्षितं तद् भवति। नक्षत्राणां त्रयोदश अंशाः, 20 कलाः, राशीनां 30 अंशाः, आहत्य 12 राशीनां वा 27 नक्षत्राणां भवति 60 अंशाधिक 300 अंशात्मकम्। तर्हि तस्य एव गणना अत्र अस्माभिः मध्यमग्रहाणां साधनप्रसङ्गे क्रियते। अत्र वेदेन यद् एतस्य सत्यतायाः निर्धारणं भवति तस्य कृते अपि 13 अंशाः, 20 कला नक्षत्रस्य मानं, 30 अंशाः राशेः मानं। तस्य अनुसारेण एव आकाशस्य वेदं कर्तव्यम्। यदि तस्य आधारेण वेदं न क्रियते तदा गणितद्वारा यद् प्राप्तं तस्य सत्यतायाः ज्ञानं कदापि भवितुं नार्हति। अतः आकाशे यद् दृष्टं तत् पृथक्, गणितद्वारा यद् कृतं तत् पृथक्। अनयोः साम्यता कथं स्थाप्यते? तत्र कदाचित् क्लेशः अनुभूयमानं भवत्येव, परन्तु निरन्तरवेदेन तस्य अपि समाधानं भवितुमर्हति। यथा मया चन्द्रस्य शुक्लपक्षस्य ज्ञानं कथं? यदि पश्चिम दिशि यदि चन्द्रस्य ह्रासः भवति तदा धवल जी कः पक्षः? किं पृष्टवान् महोदय? चन्द्रस्य पश्चिम भागस्य यदि ग्रासः भवति तदा कः पक्षः? कृष्णपक्षः। कृष्णपक्षः। यदि पूर्व भागे यदि चन्द्रस्य ह्रासः भवति तदा शुक्लपक्षः। शुक्लपक्षः। इतोपि अस्ति वा? हाँ महोदय, इतोपि। कः वदति? उच्यतां, कः वदति? यदि चन्द्रस्य पश्चिम भागस्य ग्रासः भवति तदा तु कृष्णपक्षः भवति। यदि पूर्वी दिशां ग्रासः भवति तदा तु शुक्लपक्षः भवति। साधु साधु। तेनैव दर्शनम् अदर्शनं वा भवति। चन्द्रस्य निरन्तर अध्ययनेन एव मया एतस्य ज्ञानं चन्द्रद्वारा एव प्राप्तं। तर्हि आकाशस्य आदिनं दर्शनं भवतु। आदिनस्य दर्शनेन किं लभ्यते? तत्रापि रहस्यात्मकं। तर्हि आरात्रौ तस्य अध्ययनं भवेत्। आरात्रौ आदिनं यदि अध्ययनं क्रियते चेत् तदा अस्माकं स्थितिः प्रजापतिवत् भवति। यतोहि प्रजापति
तेषां कृते दिनरात्रिश्च अभावः। तेषां कृते रात्रि न भवति, दिनं न भवति, तेषां कृते अहोरात्रं न भवति, तेषां दिनमेव अहोरात्रम्, अहोरात्रमेव दिनं, तेषां कृते दिनरात्रि अभावः। प्रजापतिवत् अस्माकं स्थितिः भवेत्, अर्थात् अस्माकं सामर्थ्यं तथा भवति यथा शास्त्रस्य पुनर्निर्धारणं कर्तुम् अस्माकं सामर्थ्य भविष्यति यथा आकाशस्य आदिनं दर्शनं क्रियते। अत्र पुनः आगच्छामि। अत्र उच्च नामक स्थानं किं करोति? उच्च नामक स्थानं ग्रहान् पूर्वाभिमुखीं प्रेरयति, पूर्वाभिमुखीं प्रेरयति। तत्र पूर्वाभिमुखीं प्रेरणस्य पूर्वाभिमुखी गति इत्यस्य कारणं भवति उच्चः एव। तर्हि ग्रहाणां द्विधा गति, द्विधा गति नाम योजनात्मक कोणात्मक। तत्र कोणात्मक गति इत्यस्मिन् कारणमस्ति शीघ्रोच्च मंदोच्च नामक स्थानं, पात नामक स्थानम्। एतेषां तर्याणाम् आधारेणैव अस्माभिः ग्रहेषु गति दृश्यते, गण्यते। तर्हि अत्र ग्रहाणां द्विधा गति प्राप्तं, तथा कोणात्मिका गति भवति राश्यंश कला विकलायां गति। तर्हि कोणात्मिका गति अपि द्विधा, कोणात्मिका गति अपि द्विधा, दक्षिणोत्तरा गति ग्रहाणां, पूर्वापरा गति। पूर्वापरा गति यथा ग्रहाणाम् अस्ति तत्र कारणमस्ति शीघ्रोच्च मंदोच्च नामक स्थानं। ग्रहाणां दक्षिणोत्तरा गति यथा भवति तत्तत् कारणं वर्तते पातः। चंद्रादि ग्रहाणां यद् पातस्थानं वर्तते तदेव कारणं वर्तते दक्षिणोत्तरा गति इत्यस्य मूलकः। तर्हि अत्र ह्यस्मिन् दिने अस्माभिः यद् श्रुतं, यद् पठितम्, आस्वादितं तद् भवति ग्रहाणां प्रागतित्वं। ग्रहाणां प्रागतित्वं तत्र कारणं शीघ्रोच्च नामक स्थानं, शीघ्रोच्च नामक मंदोच्च नामक स्थानं। तर्हि शीघ्रोच्च नामक स्थानं तु पंचतारा भौमादि पंचतारा ग्रहाणां प्रभावयन्ति, परन्तु समेषां शीघ्रोच्च स्थानानि पृथक् पृथक् सन्ति। एवमेव मंदोच्च नामक स्थानं सूर्यादि सप्तग्रहाणां कृते प्रभावम् उत्पादयन्ति। तत्र सूर्यचन्द्रयोः कृते शीघ्रोच्च नामक स्थानं नास्ति। अतः तयोः केवल मंदफल संस्कारेणैव सूर्यचन्द्रयोः स्पष्टा स्थितिः आयाति। परन्तु भौमादि पंचतारा ग्रहाणां कृते शीघ्रोच्च साधनमपि कर्तव्यं, मंदोच्च साधनमपि कर्तव्यं। तेषां कृते केवल एतस्य उपकरणेनैव, एतस्य अनुसरणेनैव साधनं न भवति। अतः मंदोच्च स्थानानि तु समेषां ग्रहाणां, परन्तु शीघ्रोच्च स्थानं भवति भौमादि पंचतारा ग्रहाणाम्। अर्थात् भौमादि पंचतारा ग्रहाणां पूर्वापरा गति यथा दृश्यते तत्र कारणभूतं भवति शीघ्रोच्च मंदोच्च नामक अनयोः स्थानयोः कारकत्वं तत्र भवति। परन्तु सूर्यचन्द्रयोः कृते केवलमेकं मंदोच्च नामक स्थानमेव तयोः प्रभावयति। परन्तु अत्रापि ध्यातव्यं समेषाम् उच्चस्थानानि शीघ्रोच्चस्थानं वा मंदोच्चस्थानं वा पृथक् पृथक् स्यात्। सूर्यस्य मंदोच्चं यद् भवति तद् उच्चं चन्द्रस्य कृते न प्रभावयति, चन्द्रस्य यद् उच्चं भवति तद् भौमस्य कृते न प्रभावयति। अत्र केवल मंदोच्चं तु भौमस्य मंदोच्चस्थानं, भौमस्य शीघ्रोच्चस्थानं, जीवस्य शीघ्रोच्चस्थानं, शनेः शीघ्रोच्चस्थानं यथा अस्ति एतेषां त्रयाणां शीघ्रोच्चस्थानम् एकमेव। यतोहि
मध्यमाधिकारे ध्यानेन शृणुमः। युगे सूर्यज्ञ शुक्राणां हा चतुष्करदार्णवा कुजार्की गुरु शिखराणां भगना पूर्वयायिनां कुजार्की गुरु शिखराणाम् एतेषां शिखरोच्चानां भगणमानानि तथा भवन्ति यथा सूर्यस्य बुधस्य शुक्रस्य भगणमानानि यथा भवन्ति एकस्मिन् महायुगे तद्वत् एव शिखरोच्चस्य भौम शिखरोच्चस्य बृहस्पति शिखरोच्चस्य शनि शिखरोच्चस्य मानं भवति। अतः तत्र ध्यानं देयम्, तत्रापि ध्यानं देयम्। एतेषां कृते एका एव स्थितिः। जन्म पत्रिका यदि अस्माकं सम्मुखे आगच्छति प्रायः जनाः हस्त विरचितं वा यन्त्रेण यदि विरचितं जन्म पत्रिका अस्माकं सम्मुखे आगच्छति तदा झटिति एव अस्माभिः उच्यते, उद्घोष्यते एतस्य फलम् एवम् अस्ति, एतस्य फलम् एवम् अस्ति। सर्वादौ परीक्षा कर्तव्या। एकवारं मया दृष्टं सूर्य यत्र भवति तथा चतुर्थे स्थाने बुधः स्थापितः। तर्हि दैवज्ञः एवं भवति यथा फलम् आदेशयति स्म। परन्तु तथा भवितुं नार्हति। सूर्यबुद्धयोः न्यूनता, अन्योः अन्तरस्य न्यूनता, सर्वाधिक अन्तरं 27 अंशात्मकं भवितुम् अर्हति। तत्र कारणं शुक्रस्यापि एवं तथा केचन अंशाः निर्धारिताः। अन्येषां कृते अपि किमपि निर्धारितं वर्तते। तस्य निर्धारणस्य कारणं भवति शीघ्रोच्च मन्दोच्च पाठ। एतेषां त्रयाणामेव तत्र कारकत्वं भवति। अतः तद् ध्यातव्यम्। अत्र ग्रहाणां पूर्वापरागतिः भवति, तत्र कारणं भवति मन्दोच्च नामक स्थानं, शीघ्रोच्च नामक। किमर्थं मन्दोच्च नामक स्थानं प्रभावयति, शीघ्रोच्च नामक स्थानं किमर्थं प्रभावयति? यतोहि तत्र प्रभावः चुम्बकत्वं वर्तते, आकर्षणं वर्तते। यथा अस्माकम् आकर्षणं सूर्यसिद्धान्तस्य अध्ययने, अतः अस्माकं कृते सूर्यसिद्धान्तस्य अध्ययनमेव उच्चम्। सूर्यसिद्धान्तस्य अध्ययनं करणीयम्। अतः केचन 2:30 एव उत्थाय अध्ययनं कृत्वा कक्षायाम् आगच्छन्ति, केचन 3:30, केचन पादोनचतुर्वादने कक्षायाम् आगच्छन्ति। तर्हि तत्र कारणम् अस्ति मन्दोच्च। अत्र आकर्षणभूता भवति सूर्यसिद्धान्तस्य अध्ययनम्। एवमेव ग्रहाणां कृते मन्दोच्च नामक यद् स्थानं वर्तते तद् आकर्षयति, ग्रहान् प्रेरयति, पूर्वाभिमुखीं गतिं करोतु। तत्र कारणम् एतद् वर्तते। तर्हि मन्दोच्च नामक स्थानम् अत्र अस्ति। इतः अग्रे 6 राशिः वर्तन्ते, पृष्ठे अपि 6 राशयः वर्तन्ते। अग्रे ये 6 राशयः वर्तन्ते तेषाम् उपरि कथं प्रभावः, पृष्ठे ये 6 राशयः भवन्ति तेषाम् उपरि कथं प्रभावः इत्यस्मिन् विषये श्रुतं। पुनः एकवारं मन्दोच्च वा शीघ्रोच्च नामक स्थानं यत्र वर्तते ततः अग्रिम 6 राशिषु यदि ग्रहस्य मध्यम ग्रहस्य स्थानमस्ति तदा कथं गणना कर्तव्या। एवमेव मन्दोच्च वा शीघ्रोच्च नामक स्थानं यत्र अस्ति ततः पृष्ठे 6 राशिषु यदि ग्रह अस्ति चेत्, मध्यम ग्रह अस्ति चेत् तदा गणना कथं भवति। पुनः उच्च स्थानात् अग्रिम 6 राशिषु यदि मध्यम ग्रह स्यात् तदा स्पष्ट ग्रह कुत्र भवति। यदि उच्चात् पृष्ठे 6 राशिषु यदि मध्यम ग्रह स्यात् तदा स्पष्ट ग्रहस्य स्थिति अग्रे वा पृष्ठे, तदा एतस्मिन् विषये उच्यते उच्चे आकर्षण भवति, उच्चे आकर्षण भवति। अतः यदि पृष्ठे 6 राशिषु यदि ग्रह स्यात्, मध्यम ग्रह यदि पृष्ठे 6 राशिषु स्यात् तदा स्पष्ट ग्रह अग्रे, मध्यम ग्रह पृष्ठे भवति। किमर्थं? यांत्रिकं ग्रहं नाम मध्यम ग्रह। मध्यम ग्रह यंत्रवत् कार्यं करोति। यथा स्विच ऑन क्रियते दर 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 एकमेव स्थिति। यदा गति वर्धनं क्रियते चेत् तदा गतेः वर्धनं भवति। अन्यथा लाइट स्विच ऑन क्रियते, लाइट यथा 20 वोल्ट
20 वोल्ट गोलदीपः वर्तते चेत् श्वेत गोलदीपः अस्ति चेत् तद्वत् एव प्रकाशः सर्वत्र भवति 20 वोल्ट वत्। अत्रापि तथा मध्यमग्रहः तु यन्त्रवत् कार्यं करोति। अद्य यथा गति श्वः अपि तथा सृष्टि आरभ्य अद्यावधि पर्यन्तं प्रत्येकस्मिन् दिवसे यथा सूर्यस्य 69 कला अष्टविकला एषा वर्तते सूर्यस्य। एतस्य चित्रमपि समूहे प्रेषयामि। तर्हि केषां ग्रहाणां मध्यमा गतिः कियत् वर्तते तद्विषये समूहे प्रेषयामि। केवल सूर्यस्य एव उदाहरणं स्वीकरोमि। सूर्यस्य मध्यमा गतिः भवति 69 कला अष्टविकला, अष्टौ विकलाः। तर्हि एतस्य मध्यमा गतिः प्रत्येकस्मिन् दिने एतावत् गतिं सम्पूर्य एव अद्य मध्यमा स्थितिः अस्माभिः सूर्यस्य प्राप्यते। परन्तु स्पष्टग्रहः तथा नास्ति। स्पष्टग्रहः प्राणभूतः, तत्र प्राणस्य सञ्चारः। यस्मिन् प्राणस्य सञ्चारः भवति तेषां गतिः न्यूना अधिका भवितुम् अर्हन्ति। यथा अस्माकं स्थितिः कश्चिन् दिने बहु आनन्देन अध्ययनम् आस्वाद्यते, कस्मिंश्चित् दिने अपि तथा न अनुभूयमानम् अस्ति। तत्र अपि यतोहि अस्मासु तु प्राणस्य सञ्चारः अस्ति। तद्वत् एव स्पष्टग्रहे कदाचित् अधिकता न्यूनता वा अस्ति, यतोहि स्पष्टग्रहः प्रभावितः भवन्ति। परन्तु कंप्यूटर द्वारा यथा कुण्डलेः जन्मपत्रिकायाः फलादेशः क्रियते, तत्र राजा भवति, रङ्कः भवति, अन्योः फलादेशः तत्र उपस्थाप्यते। परन्तु दैवज्ञः यथा करोति अत्र बलाधिक्येन फलं भवेत्। अतः राजा भोज अस्ति, वंशानुक्रम परंपरया राजा भोज गंगुतेली अन्योः नाम तु सर्वे जानन्ति। भोजनगर्यां 1034 समीपं वर्तते। तत् समये भुज नामक नगरी आसीत् मध्यप्रदेशे। तत्र अन्योः जन्म अभवताम्। तर्हि अन्योः जन्म तस्मिन् काले तयोः नाम एकस्मिन् स्थाने कथं, यतोहि अन्योः जन्म तु एकस्मिन् स्थाने अभवत्। तर्हि राजा भोजः तु राजपुत्रः। परन्तु गंगुतेली तरह तेलस्य कार्यं यः करोति, तर्हि सत्सोपीडनस्य यद् कार्यं कृत्वा तेलस्य निष्कासनं करोति, तस्य पुत्रः गंगुतेली। अन्योः नाम एकस्मिन् स्थाने किमर्थम् अस्माभिः दीयते, तत्र कारणमस्ति। अन्योः जन्मकालयोः मध्ये केवल 30 उपनिमेषाणां 30 सेकेण्ड्तः अपि न्यूनम् अन्तरम् अन्योः मध्ये। जन्मपि एकस्मिन् स्थाने कालयोः अपि कदाचित् न्यूनमेव अन्तरम्। तर्हि नाममात्रमेव अन्तरम्। तर्हि अन्योः जन्मपत्रिका तु एका एव। अन्योः जन्मपत्रिकायां योगः अपि योगियोः अपि साम्यता दृश्यते। तर्हि दशमेश लग्नेश पंचमेश एतेषां सम्बन्धः भवेत्। पंचम नाम बुद्धिस्थानं, विद्यास्थानं। पंचम स्थानं वर्तते उदरस्थानं। दशम स्थानं वर्तते पितृपादानां कृते, राजकार्याणां कृते। कर्मक्षेत्रं तद् वर्तते लग्न शरीरं। तर्हि तेन किं ज्ञायते? तेन ज्ञायते अस्य जातकस्य बुद्धौ उपरि पितृपादानां प्रभावः, शरीर उपरि पितॄणां पादानां प्रभावः भवति। राजा भोजः तस्मिन् जन्माङ्गे ये योगाः, ते एव योगाः गंगुतेली जन्मपत्रिकायामपि। परन्तु योगाः तु समानाः, परन्तु फलादेशः कथं पृथक् पृथक् भवति तत्र पश्यन्तु। तत्र कारणं भवति
अनयोः परिस्थिति अंतरम। एकस्य पिता तु राजा, अपरस्य पिता तेली। एकस्य पिता तु राजा, अपरस्य पिता तेली। राजा राजपुत्रः अस्ति, तस्य कुण्डल्यां लग्नेश पंचमेश दशमेश योः एतेषां त्रयाणां सम्बन्धः योगः चतुर्विध योगः योगेषु कोऽपि योगः तत्र भवति। तत्र तस्य फलं भवति लगन अर्थात् शरीर पंचम अर्थात् बुद्धि दशम अर्थात् कर्म। कर्म शरीर बुद्धि एतेषां त्रयाणां स्थितौ एकरूपता। अर्थात पिता यथा अस्ति, पिता शरीरं यथा अस्ति तद्वदेव शरीरं वर्तते जातकस्य। एकस्य पिता इति मन्ये एकस्य पिता भवति 6 फीट, अपरस्य पिता वर्तते 5 फीट। अनयोः योगं तु एकमेव, अनयोः योगं तु एकमेव। पंचमेश सप्तमे पंचमेश दशमेश लग्नेश एतेषां त्रयाणां सम्बन्धेनैव फलम्, परन्तु फल स्थापने पृथक्ता भवति इति तु मानवः एव कर्तुं शक्यते, जीवित जनः एव कर्तुं शक्यते, कंप्यूटर तथा कर्तुं न शक्यते। प्रोग्रामिंग वर्तते तत्र। अतः अद्य कंप्यूटर युगं वर्तते, तदपि अस्माकं समेषां पार्श्वे जनाः प्रायः आगच्छन्ति हस्तद्वारा एव कुण्डली निर्माणं कुर्वन्तु। तत्र जनानां कृतं यद् जन्मपत्रिका निर्माणं तत्र दोषाः अपि बहुधा अस्माभिः दृश्यन्ते। यतोहि कंप्यूटर मध्ये गणित प्रदत्तं दोषः तु नास्ति प्रायः, परन्तु मानवैकृत जन्मपत्रिका निर्माणे तु प्रायः दोषाः अपि दृश्यमानं। तदपि जनाः यजमान वदन्ति कि जन्मपत्रिका तु हस्तेन एव कर्तव्या। तत्र कारणम् एतदेव, यतोहि योगः अनयोः एकमेव, परन्तु फलं पृथक् पृथक् स्यात्। यतोहि परिस्थितिभेदः, यतोहि ज्योतिषशास्त्रस्य त्रयाणाम् आधारेणैव फलादेशस्य आधारः भवति। देशकालपरिस्थिति, देशयोः अन्तरं न भवेत्, तदा एका परिस्थितिः। कालयोः भेदः नास्ति, अत्र देशयोः भेदः अत्र नास्ति। राजा भोज गंगू तेली कालयोः भेदः अपि अत्र नास्ति, देशकालयोः भेदः अत्र नास्ति, परन्तु अत्र परिस्थितिभेदः। राजा भोज इत्यस्य पिता राजा, राजा भोज इत्यस्य माता राज्ञी, परन्तु तेली इत्यस्य पिता अपि तेली, माता तेली भार्याः। तर्हि तद एव परिस्थिति, सा एव परिस्थिति पृथक् पृथक् स्यात्। अतः ग्रहाणां स्पष्टीकरणे स्थिति महत्वपूर्णा। कुत्र उपविश्य अस्माभिः दृश्यते, कुत्र उपविश्य तत्र गणना क्रियन्ते। ग्रह तर्हि कदाचित् फलिते गमनं भवति, तर्हि फलितस्य अपि महती भूमिका वर्तते सिद्धान्तस्य प्रतिपादने। अनेनैव मया तर्हि अन्यत्र गमनं क्रियते। एतदेव दोषः अस्माकं मानवानाम्, एतद् दोषः तु अस्ति, एषः दोषः तु अस्ति। तदपि गुणमपि भवितुमर्हति। केचन दोषाः अनुमनन्ति, केचन गुणाः। परन्तु पुनः एकवारम् आगच्छामि। मन्दोच्च नामक स्थाने आकर्षणं, मन्दोच्च नामक स्थानं प्रभावयन्ति। अग्रिम षड्राशिषु यदि ग्रहः भवति तदा मन्दोच्च नामक स्थानं ग्रहान् अग्रे गम्यमानं यः ग्रहः अस्ति तत्र तस्य गतौ ह्रासः क्रियते। चुंबकत्वं वर्तते उच्च नामक स्थाने। ग्रहस्य गति न्यूना भवति, अर्थात मंद गति भवति। सन्निकटे भवति चेत उच्चात् किंचित् अग्रे, तदा मंदतरा। इतोपि किंचित् अग्रे गच्छते चेत तदा मंदा। अर्थात यदि राश्यंश कला विकलात्मक मानं मंदोच्चस्य यद् भवति, ततः यदि अग्रिम त्रिषु राशिषु यदि ग्रहस्य स्थितिः स्यात्, मध्यम ग्रहस्य स्थितिः स्यात्, तदा मध्यम ग्रहात् स्पष्ट ग्रह पृष्ठे अस्ति। एवमेव यदि राश्यंश कला विकलात्मक मानं
मंदोच्चात् पृष्ठे यदि ग्रहस्य स्थानम् अस्ति तदा तत्र स्पष्टग्रहः अग्रे मध्यमग्रहः पृष्ठे स्यात्। यतोहि उच्चे आकर्षणं, तेन आकर्षणेन एव ग्रहः शीघ्रं धावति। यथा ये बालकाः अध्ययने तेषां रुचिः नास्ति, ते यदा विद्यालये गच्छन्ति तदा तेषां गतिः न्यूना। परन्तु यदि गृहे आगमनं यदा अवकाशः भवति, छुट्टी यदा भवति, तदा गृहे गमनं प्रति गति तेषां वृथा कार्य, तेषां कृते उच्चस्थानं पृथक् पृथक् स्यात्। परन्तु ये सम्यक्तया पठन्ति, ये शास्त्रस्य अध्ययनं बहु सम्यक्तया कुर्वन्ति, तेषां कृते विश्वविद्यालये गमनं समये तेषां गति बहु शीघ्रतया भवति। परन्तु आगमन समये तथा गति न भवति। एवमेव उच्चं प्रति यदि ग्रहस्य गमनं भवति, उच्चात् पृष्ठे षड्राशिषु यदि मध्यम ग्रहस्य स्थितिः स्यात् तदा स्पष्टग्रहः अग्रे भवति, मध्यम ग्रहः पृष्ठे। एवमेव यदि मंदोच्चात् अग्रे षड्राशिषु यदि ग्रहस्य स्थितिः स्यात् तदा मध्यम ग्रह अग्रे स्पष्ट ग्रह पृष्ठे स्यात्। तत्र विरुद्धा स्थितिः तत्र भवति। तर्हि मध्यम स्पष्ट ग्रहयोः अन्तरमेव मन्दफलम् इति मन्दप्रतिवित्ते। तर्हि मध्यम ग्रह स्पष्ट ग्रह अनयोः अन्तरं भवति शीघ्रफलं शीघ्रप्रतिवित्ते। शीघ्रप्रतिवित्तं नाम किं, मन्दप्रतिवित्तं नाम किम्, उच्च नाम किं? पुनः एकवारं वदामि। इतः प्राक् पूर्वमेव उक्तं, वस्तुतः अत्र प्रासङ्गिक वर्तते। उच्च नामक भूकेन्द्रात् दूरतमं स्थानम् उच्चः, भूकेन्द्रात् समीपं स्थानं नीचः, भूकेन्द्रात् दूरतमं स्थानम् उच्चः, भूकेन्द्रात् समीपं तमं स्थानं नीचः। तर्हि अत्र ग्रहाः कुत्र भ्रमन्ति? ग्रहाः भ्रमन्ति स्वस्वकक्षायां। तेषां गणना कुत्र क्रियन्ते? तेषां गणना क्रियन्ते क्रान्तिवृत्ते। क्रान्तिवृत्तं तु अस्माभिः कल्पितम्। अस्माभिः भूसापेक्षद्वारा अस्माभिः यद् कल्पितं तद् क्रान्तिवृत्तं। क्रान्तिवृत्ते वस्तुतः सूर्यस्य भ्रमणमपि क्रान्तिवृत्ते न भवति। परन्तु यथा यत्र यत्र क्रान्तिवृत्तं गच्छति तत्र तत्र सूर्यस्य भ्रमणं भवति। अनेनैव क्रान्तिवृत्तेव सूर्यः भ्रमति इति उद्घोष्यते। यतोहि सूर्यस्य कक्षा तु दूरे, भूसापेक्ष वृत्तं यद् कल्पितं तद् भवति क्रान्तिवृत्तं। ततः उपरि यद् वृत्तं वर्तते तद् भवति चन्द्रकक्षा। एवमेव बुधस्य कक्षा शुक्रस्य ऊर्ध्वोर्ध्वक्रमेण चन्द्रादारभ्य शनिपर्यन्तं ग्रहाणां कक्षा। अत्रापि ध्यातव्यं, सूर्यस्य कक्षा दूरे, चन्द्रक्रान्तिवृत्तं सन्निकटे, यतोहि भूसापेक्षं निर्मितं। परन्तु सूर्य यत्र यत्र गच्छति तत्र तत्र क्रान्तिवृत्तम् अस्माभिः कल्पितं। यतोहि आधारः अस्माकं कृते आधारः अपेक्षितः, आधारो अधिकरणम्। अतः आधारः अस्माभिः प्राप्तः, सः आधारः भवति क्रान्तिवृत्तं। क्रान्तिवृत्ते सूर्यः सञ्चरति इति अस्माभिः उद्घोष्यते। राशिचक्रे सूर्यस्य भ्रमणं भवति इति अस्माभिः उद्घोष्यते। तेनैव क्रान्तिवृत्तद्वारा एव पातस्य ज्ञानं भवितुमर्हति, ग्रहणादीनां ज्ञानमपि तत्र भवितुमर्हति। क्रान्तिवृत्ते एव गणना कर्तव्या, यतोहि राशीनां स्थापनम् अत्र भवति। मन्ये अत्र दृश्यते कथं 3 डायमेन्शन् इत्यस्य स्थापने कदाचित् क्लेशः अनुभूयमानम् अस्ति। यतोहि 3 डायमेन्शन् तु सम्मुखे भवति चेत् तदा तु सम्यक्तया भवितुमर्हति। परन्तु अत्र प्रयासं करोमि। आचार्य सत्यं सत्यं एवं क्रियते। अत्र अस्मिन् वृत्ते चन्द्रः भ्रमति, अस्मिन् वृत्ते सूर्यः भ्रमति। अन्यपातस्थानं वर्तते राहु, पूर्वी सम्पातस्थानम्, एवमेव पश्चिमे केतु। तर्हि अत्र क्रान्तिवृत्तं यथा अस्माभिः कल्पितं वा अस्माभिः यद् चिह्नितम् अस्माभिः
तद ततः एव गणना अयः आधारः। वस्तुतः चन्द्रः तु क्रान्तिवित्ते न भ्रमति, परन्तु तेषां चन्द्रस्य गणना क्रान्तिवित्ते एव क्रियते। क्रान्तिवित्ते एव तेषां गणना। भौमः स्वविमण्डले भ्रमन्ति, परन्तु तेषां गणना क्रान्तिवित्ते एव क्रियते। अतः एतेषां संस्काराणाम् आवश्यकता भवति। यदि सर्वे एव ग्रहाः वृत्तेव भ्रमन्ति, एकस्मिन् वृत्तेव भ्रमन्ति चेत् तदा संस्काराणाम् अपेक्षा एव नास्ति। संस्काराणाम् अपेक्षा अस्ति, तत्र कारणभूता अस्ति ग्रहाणां कक्षा भिन्ना भिन्ना, परिणावशात् भिन्ना, तद्वशात् भानि भुञ्जते, तत्रैव कारणमस्ति। अतः अत्र ध्यातव्यं। किं ध्यातव्यं भवति? अत्र ध्यातव्यम् अस्ति यत् ग्रहाणां कक्षा पृथक् पृथक् स्यात्। ग्रहाणां कक्षा पृथक् पृथक् अस्ति, अतः तत्र एतस्य प्रभावः पृथक् पृथक् अनुभूयमानम् अस्ति। अत्र पुनः एकवारं पूर्वाभिमुखी ग्रहाणां यथा भवति तत्र कारणं भवति मंदोच्च हृदयोच्च नामक स्थान। यदि ग्रहात् अग्रिम षड्राशिषु यदि उच्चः भवति, उच्च स्थानमत्तर ततः प्राक् षड्राशिषु पश्चात् षड्राशिषु यदि ग्रहः अस्ति तदा कथं भवति तद् तु अस्माभिः आस्वादितं। परन्तु यदि ग्रहस्थानम् अत्र अस्ति तथा अग्रिम षड्राशिषु यदि ग्रहः स्यात् उच्चः स्यात् तदा कथं क्रियते? तद्वत् अपि यथा यथा उच्च द्वारा क्रियते तद्वत् एव तस्य विरुद्ध अत्रापि भवति। उच्च मध्यम ग्रहात् अग्रिम षड्राशिषु भवति तदा कदा भवति? उच्च मध्यम ग्रहात् अग्रिम षड्राशिषु ग्रह कदा भवति? यदा स्पष्ट ग्रह अग्रे मध्यम ग्रह पृष्ठे स्यात्। एतस्य विरुद्ध स्थितिः वर्तते। यथा उच्चात् प्राक् षड्राशिषु यदि ग्रह स्यात् तदा स्पष्ट ग्रह अग्रे मध्यम ग्रह पृष्ठे। यदि उच्चात् अग्रिम षड्राशिषु यदि ग्रह स्यात् तदा मध्यम ग्रह अग्रे स्पष्ट ग्रह पृष्ठे भवति। अनयोः अन्तरमेव फलं शीघ्र प्रतिवृत्ते शीघ्र फलं मंद प्रतिवृत्ते मंद फलम् इति अस्माभिः गणितद्वारा प्राप्यते, गण्यते। अत्र एतावत् पर्यन्तं हयस्तनदिने अस्माभिः पठितं। वस्तुतः एतस्य उपयोगिता क्षणे क्षणे पदे पदे भवति। अतः पुनः पुण्येन एतस्मिन् विषये पृष्ठपेषणं क्रियते। यतो पृष्ठपेषणद्वारा एव ज्ञानस्य सूक्ष्मतमं स्तरम् अस्माभिः प्राप्यते। अग्रे अग्रे चलामः। अग्रे पात विषये अपि वक्तव्यम्। पातः किं कार्यं करोति, पातः किं करोति तदा एतस्मिन् विषये उच्यते। दक्षिणोत्तरतोऽप्येवं पातो राहुः स्वरंहसा विक्षिप्यत्येष विक्षेपं चन्द्रादीनामवक्रमात्। दक्षिणोत्तरतः अप्येवं पातो राहुः स्वरंहसा। तर्हि स्वरंहसा स्वर पातः पातः राहु पातः राहु अस्ति। कस्य पातः राहु? केवल चन्द्रस्य पातः एव राहु। पूर्वी पातः एव राहु, पश्चिमी पातः तु केतु एव। अर्थात् चन्द्रस्य पूर्वी पातः स्वगत्या नाम स्वरंहसाः इत्युक्ते स्ववेगात्। तर्हि तत्र वेगस्य कारणं किम् अस्ति? कारणमस्ति दक्षिणोत्पातः ग्रहान् दक्षिणोत्तरतः अपि एवं स्वरंहसाः, अर्थात् ग्रहान् प्रेरयति, दक्षिणोत्तरे प्रेरयति पातः। तर्हि तस्य प्रेषणं किम् अस्ति? विक्षिप्यत्येषः, विक्षेपति एषः, विक्षेपम्, एतदेव विक्षेपम्। पातः नाम राहु। अत्र राहु किमर्थं राहु गृहीतः? चन्द्रादीनामक्रमात्, क्योंकि चन्द्रस्य पातः तु राहु एव। अतः राहु यथा चन्द्रं दक्षिणोत्तरे विक्षेपयति तद्वत्
अन्येषां ग्रहाणां पातस्थानम् अन्यान् भौमादि पंचताराग्रहान् दक्षिणोत्तरे प्रेषयति इति अत्र उद्घोष्यते। अपक्रमः, अपक्रमः नाम यथा अपक्रम अस्ति, अपक्रम नाम क्रांतिवृत्तं यत्र अस्ति, क्रांतिवृत्तं वृत्तं यत्र अस्ति ततः यावत् उत्तरे वा दक्षिणे अन्तरं ग्रहस्य भवति वा तस्य वृत्तस्य भवति तावदेव अपक्रमः, तावदेव अपक्रमः, तावदेव अपक्रमः। क्रांतिवृत्तात् यावत् उत्तरे दक्षिणे वा ग्रहस्य विमण्डलं भवति तस्मिन् विमण्डले ग्रहस्य स्थानं यथा अस्ति तद् स्थानमेव अस्ति विक्षेपः। तर्हि विक्षेपः कः उत्पाद्यति? विक्षेपः उत्पाद्यति पातः। तर्हि पातः अपि द्विधा, पूर्वीपातः पश्चिमीपातश्च। चन्द्रस्य पूर्वीपातस्य नाम राहु, पश्चिमीपातस्य नाम केतु। तर्हि यदि पूर्वीपातः अन्येषां ग्रहाणां कृते पातः पूर्वीपातः पश्चिमीपातः एव संज्ञा दीयते। तर्हि पातद्वयं, तर्हि पूर्वे यद् पातं वर्तते, पूर्वे यः पातः अस्ति सः ग्रहान् प्रभावयति, वा पश्चिमे यः पातः अस्ति सः ग्रहान् प्रभावयति, तत्र कथं ज्ञायते? एतस्य समाधानम् अग्रे वक्ष्यति। उत्तराभिमुखं पातो विक्षिप्य परार्धगा ग्रहं प्राग्भगणादस्तो याम्यायाम् अपकर्षति ग्रहम्। एतस्मिन् विषये उपपत्तौ पठामः। चन्दादिग्रहाणां बिम्बानि क्रान्तिवृत्ताद् अन्यत्र स्वस्वविमण्डले प्रचलन्ति, ग्रहाः स्वस्वविमण्डले प्रचलन्ति, तेषां विमण्डल स्थानानि तु क्रान्तिवृत्तात् अन्यत्रैव। क्रांति विमण्डलयोः प्रथम योग बिंदु राहु। तर्हि क्रांतिवृत्त चंद्र विमण्डलयोः प्रथम योग बिंदु राहु। ग्रह बिंबगतं कदम प्रोत वृत्ते यत्र लगति तत्र ग्रहस्थानं। तर्हि ग्रहस्थानं कुत्र अस्ति इत्यस्य ज्ञानाय ग्रह बिंबगतं, ग्रह बिंबं यत्र अस्ति ततः गम्यमानं वृत्तं कदम प्रोत वृत्तं भवति। कदम अत्र कदम स्थानस्य ज्ञानं क्रियते। कदम कुत्र अस्ति? ये गोल परिभाषां पठन्ति तेषां कृते तु सुविधा, परन्तु ये कदम्ब प्रथमवारमेव श्रुतं, प्रथमवारं प्रायः न श्रुतं, यतोहि कदम्ब फल तु प्रायः दृश्यते एव। दक्षिणे उत्तरे अनयोः भारतस्य दक्षिणभागे उत्तरभागे अनयोः स्थाने कदम्ब फलं तु भवत्येव। कदम्ब फलम् अस्ति, अतः कदम्ब फलवत् एक कदम्ब वृत्तम् इति कल्पितम्। कदम्ब तारास्थानं यत्र अस्ति ततः 24 अंशान्तरे कदम्ब तारायाः स्थानम्। कदम्ब तारातः कदम्ब तारायाः कृते कदम्ब वृत्तं कल्प्यते इति अत्र पश्यन्तु। अत्र इति मन्ये ध्रुवतारा, अत्र भवति कदम्बतारा। एवं परितः ध्रुवपरितः 24 अंशान्तरे कदम्बवृत्तं निर्मीयते। कदम्बवृत्ते कदम्बतारा भ्रमति। कदम्बतारातः 90 अंशान्तरे क्रान्तिवृत्तम् अस्ति, अतः कदम्बस्थानं यत्र अस्ति ततः कदम्बस्थानात् ग्रहोपरि वृत्तं क्रियते। ग्रहस्थानं आचार्य सदा सदा 24 अंशात्मके अंतरे भ्रमति, यदा तस्य अभावापि भवति 24 अंशात्मक। ध्रुवात् 24 अंशान्तरे एव कदम्बतारायाः स्थानमस्ति, ततः किञ्चिदपि भवितुमर्हति। परन्तु आधुनिक गणितद्वारा अनयोः अन्तरं कदाचित् किञ्चित् न्यूनं 23 अंशात्मकम् अनुमीयते प्रायः। किन्तु यदा ग्रहः गोलसन्धौ भवति सूर्यः, तस्मिन् समये तु तत्र अभावः एव स्यात्। किमर्थं? गोलसन्धौ तु सम्पातः भवति नाडीक्रान्तिवृत्तयोः।
यदा नाडीक्रान्तिप्रत्ययो सम्पातः भवति तस्मिन् काले तु सत्यं तद् भवद्भिः यदुक्तं तद् सत्यमेव। तर्हि ध्रुवं परितः 24 अंशान्तरे कदम्बतारायाः स्थानं। तर्हि कदम्बतारातः 24 अंशान्तरे भवति क्रान्तिवृत्तस्य स्थानं। तर्हि ध्रुवात् 90 अंशान्तरे भवति नाडीवृत्तस्य स्थानं। नाडीवृत्त क्रान्तिवृत्तयोः गोलसन्धि इति स्थानं भवति। तर्हि गोलसन्धौ क्रान्तिवृत्त नाडीवृत्तयोः अभेदः, यतोहि सन्धि अस्ति तत्र सा स्थितिः वर्तते मेषादौ तुलादौ। मेषादौ यदि सूर्यस्य स्थितिः अस्ति, तुलादौ यदि सूर्यस्य स्थितिः अस्ति, तदा तदा गोलसन्धौ एव नाडीक्रान्तिवृत्तयोः मेलनम्। गोलसन्धौ एव सूर्यस्य स्थानं, तत्रैव यदि नाडीक्रान्तिवृत्तयोः मेलनमस्ति मेषादौ, तत्र मेषादौ यदि ग्रहः अस्ति तदा पूर्वी गोलसन्धौ, यदि तुलादौ यदि सूर्य अस्ति तदा पश्चिम गोलसन्धौ सूर्यस्य स्थानमस्ति। तद् सत्यमेव, परन्तु अत्र किं तस्मिन् काले ध्रुवतारा एव कदम्बतारा भवति। न तथा नास्ति, ध्रुवतारा एव कदम्बतारा नास्ति, अन्योः अन्तरं तु 24 अंशान्तरमेव। अत्र पश्यन्तु, अत्र तस्मिन् दिने इति मेषादौ दिने तुलादौ दिने तु सदा तारा या भवति, कदम्बतारा तु ध्रुवतारा एव भविष्यति, तस्मिन् दिने एव क्रान्ते अभावः भवति। अतः अंशुल जी, तथा ध्रुवतारा कदम्बतारा कदापि भवितुं नार्हति। ध्रुवतारा कदम्बतारा अनयोः मध्ये तु सर्वदा 24 अंशानामन्तरं यदि आधुनिकदृष्ट्या पश्यामः सार्धत्रयोः अन्तरम् अस्ति एव अनयोः अभेदं। परन्तु तत्र कारणं किम्? अत्र ध्रुवस्थानम्, अत्र कदम्बतारायाः स्थानम्, अनयोः एकस्मिन्नेव दिशि अनयोः स्थितिः, परन्तु अत्र अनयोः अन्तरं दृश्यते, अनयोः अन्तरं दृश्यते, परन्तु अत्र अनयोः दर्शनं न अस्ति। एतस्य चित्रद्वारा प्रेषयामि, चिन्ता मास्तु। तर्हि प्रसङ्गं यदा प्रचलति तथा पुनः आगच्छामि। अंशुलजी चित्रद्वारा उपस्थाप्य, चिन्ता मास्तु। एतस्य कृते ग्लोब् अपि अपेक्षितं, तर्हि ग्लोब् द्वारा एतस्य सम्यक् ज्ञानं भवति, परन्तु चित्रद्वारा प्रेषयामि समूहे, चिन्ता मास्तु। अत्र उत्तराभिमुखं पातो विक्षिप्य परार्धगा ग्रहं प्राग्भगणादस्तो याम्यायामपकर्षति। अत्र किमुच्यते? एतस्मिन् विषये उपपत्तौ लिखितं ग्रहबिम्बगतं कदम्बप्रोत्वृत्तं। कदम्बप्रोत्वृत्तं नाम कदम्बस्थानं यत्र अस्ति ततः ग्रहोपरि गतं वृत्तं क्रियते। ग्रह उपरि वृत्तं क्रियते कदम्बस्थानात्। ध्रुवस्थानात् यदि ग्रहोपरि वृत्तं क्रियते चेत् तदा तस्य संज्ञा भवति ध्रुवप्रोतवृत्तं। यत्र प्रोत लिखितः तत्र द्वयोः स्थितिः तत्र अस्ति। यद् प्रोतवृत्तम् अस्ति ततः गणना, ग्रहोपरि गणना। ध्रुवप्रोत नाम ध्रुवस्थानात् ग्रहोपरि गतं वृत्तं नाम ध्रुवप्रोतवृत्तं। कदम्बस्थानात् ग्रहोपरि गतं वृत्तं नाम ग्रहस्था, तर्हि कदम्बस्थानात् ग्रहोपरि वृत्तं नाम कदम्बप्रोतवृत्तं। समस्थानात् ग्रहोपरि गतं वृत्तं नाम कदम्बप्रोतवृत्तं। क्षमप्रोतवृत्तं, क्षमामि, समप्रोतवृत्तं नाम समस्थानात् ग्रहोपरि गतं वृत्तं नाम समप्रोतवृत्तं। स्थानात् ध्रुवस्थानात् ग्रहोपरि गतं वृत्तं नाम ध्रुवप्रोतवृत्तं। कदम्बस्थानात् ग्रहोपरि गतं वृत्तं नाम कदम्बप्रोतवृत्तम्। अत्र कदम्बप्रोतवृत्तस्य चर्चा क्रियते। ग्रहबिम्बगतं कदम्बप्रोतवृत्तं। कदम्बप्रोतवृत्त वदने एव
एतस्य शब्दस्य अभिप्राय एव अस्ति कदम स्थानात् गदौ परिगतं वित्तम, परंतु स्पष्टार्थम अत्र प्रतिपादितम। ग्रह बिंबगतम कदम पुरोत वित्तम क्रांति वित्ते यत्र लगति। यतो हि गणना सर्वत्र समेषां ग्रहाणां गणना मध्यमा मध्यमा स्थितेः गणना वा स्पष्टा स्थितेः गणना तु क्रांतिवित्ते एव करणीया। अतः क्रांतिवित्ते यत्र लगति तत्र ग्रहस्थानम् अस्ति। वस्तुतः क्रांतिवित्ते तु ग्रह न चलति, ग्रह तु स्वविमण्डले भ्रमति, परन्तु तस्य गणना क्रांतिवित्ते एव कर्तव्या। अतः क्रांतिवित्ते यत्र लगति कदमस्थानात् गहोपरि गतं वृत्तं यदा अस्माभिः क्रियते तद्वृत्तं क्रांतिवित्ते यत्र स्थानं तस्मात् ग्रह बिंब पर्यन्तं कदम प्रोत वित्ते विक्षेपः एव शरः इति केचन अनुमनन्ति। मया तथा एतस्मिन् विषये पृथक् स्थितिः। तर्हि विक्षेपः तत्र भवति। विक्षेपः नाम क्रांतिवित्तात् यावत् उत्तरे दक्षिणे वा स्थितिः स्यात्, क्रांतिवित्तात् यावत् उत्तरे दक्षिणे वा ग्रहस्य स्थितिः स्यात् तावदेव भवति अन्तरम् अत्र विक्षेप रूपेण इति गोलविदाम् अतिरोहितमेव। यदा गणितागत ग्रह राहु समौ भवतः, ध्यानेन पश्यन्तु एकवारम्। गणितागत ग्रह यदि राहु समः स्यात् अर्थात गणितागत ग्रह राहुश्च समौ भवतः, तदानीं ग्रह बिंबम अपि पातस्थाने क्रांतिवित्ते तिष्ठति। यथा एतेन अंशुल महोदयेन यदुक्तम्, मेष गोलसन्धौ यदि ग्रहस्थानमस्ति अर्थात चंद गोलसन्धौ भवति मेषादौ, तदा अन्योः स्थिति साम्यमेव। अत्रापि तद्वदेव पातवत् नाम यथा चंद्रपातः पृथ्वीपातः राहु भवति तद्वदेव सूर्यचन्द्रयोः स्थितिः स्यात्, तस्मिन् समये एव ग्रहणं भवति, तत्र पाततुल्यग्रहः भवति इति आदेशः कर्तुं शक्यते। परन्तु चन्द्रेण सह राहु सूर्य कुत्रापि भवति, चन्द्रेण सह राहु, तदा किं पाततुल्य चन्द्रः इति उद्घोष्यते। तर्हि व्यवहारे फलिज्योतिषज्ञाः तत्र ग्रहणयोगम् अस्ति इति प्रायः वदन्ति, परन्तु ग्रहणं नास्ति, तत्र ग्रहणयोगं नास्ति। ग्रहणयोगस्य पृथक् स्थितिः वर्तते अन्यत्र एव। अत्र पश्यन्तु पुनः एकवारं। यदि पाततुल्य ग्रह अस्ति, पाततुल्य नाम चंद्रतुल्य चंद्रपातः, चंद्रपातः पृथ्वीपातः राहु, पश्चिमीपातः केतु अस्ति। राहु स्पष्ट वा पृथ्वीपातः यथा स्पष्टः तद्वतेव चन्द्रः स्पष्टः अस्ति, तदा ग्रहणयोगः प्रायः व्यवहारे उपयुज्यमानम् अस्ति। एवमेव केतुः यथा अस्ति तत्र एव चन्द्रः, तदा चन्द्रस्य स्थितिः पात स्थाने एव तदपि उद्घोष्यते। अत्रापि तथैव उच्यते ग्रह बिंबं पात स्थाने क्रांतिवित्ते तिष्ठति। तेन तदानीं विक्षेप अभावः। विक्षेप अभावः कदा? विक्षेपकारकः तु पातः, विक्षेपकारकः पातः। चन्द्रस्य पातः पृथ्वीपातः चन्द्रं दक्षिणोत्तरे प्रेक्षयति क्रांतिवित्तात्, परन्तु पाततुल्य एव यदि चन्द्रः स्यात् तदा कथं चन्द्रः दक्षिणोत्तरे क्रांतिवित्तात् भवति? तदा न भवति। अतः पाततुल्य यदि ग्रहस्थानं स्यात् तदा तस्य विक्षेपः नास्ति। विक्षेपाभावः शराभावः। यदि शराभावः अस्ति चेत् तदा सर्वग्रहणं। यथा मध्यमाधिकारे अतिथ्योन्मीलनादिन्दो दिक्सिद्धि गणितागतात्, तत्र उन्मीलन अवस्था तत्र अस्माभिः गृहीता। उन्मीलन अवस्था तु सर्वग्रहणे एव भवितुम् अर्हति। अतः
तत्र अपि अस्माभिः यद् गृहीतं तद् तत्र अपि यद् गृहीतं तत् सर्वग्रहणे यद् उक्तं तदेव तत्र गृहीतं। यतोहि पञ्चावस्था केवल सर्वग्रहणे एव भवितुमर्हन्ति, खण्डग्रासे तु तिस्रा एव अवस्था। अतः पाततुल्य एव चन्द्रः अस्ति, तदा ग्रहणमस्ति इति न उद्घोष्यते, तत्र सूर्यस्य स्थितिः अपि दर्शनीया। परन्तु यदि यथा राहुः स्पष्टः तद्वत् एव चन्द्रः स्पष्टः अस्ति, तदा विक्षेपस्य अभावः अस्ति इति वक्तुं शक्यते, सरस्य अभावः अस्ति इति वक्तुं शक्यते। अत्र तद्वत् एव अत्र उच्यते, ग्रहः बिम्बमपि पातस्थाने क्रान्तिवृत्ते तिष्ठति, तेन तदानीं विक्षेपाभावः। यदा ग्रह अपेक्षया राहु ऊनः, यदि ग्रहस्थानं यत्र अस्ति ततः राहु स्पष्टः न्यूनम्, ऊनं नाम न्यूनम् अस्ति, बिलो बिलो वर्तते, तस्य राश्यंशकलादिमानं कथं षट् राशि का अंतरितो भवति, तदा क्रांतिवित्तात् विमंडलम उत्तरगतम विक्षेप तुल्यांतरे। अधुना बहु ध्यानेन शृण्वन्तु अयि भक्तानि। क्रांतिवित्तम् अत्र अस्ति, अत्र अस्ति विमंडलम कस्यापि ग्रहस्य, क्रांतिवित्तात् उत्तरे विमंडलम, परन्तु एतद् विमंडलम यदि अधः गच्छति तदा दक्षिणे आयाति, क्रांतिवित्तम् उत्तरे आयाति। उपरि यदि क्रांतिवित्तात् उपरि यदि उत्तरे विमंडलम दृश्यते, क्रांतिवित्तात् ग्रहस्थानं यदि उत्तरे, तदा उत्तर विक्षेपः। यदि क्रांतिवित्तात् ग्रहस्थानं दक्षिणे, तदा दक्षिण विक्षेपः। एतस्य समाधानम् अत्र उपस्थाप्यति। क्रांतिवित्तात् यदा यदा न्यूनः अस्ति पातस्य मानं, तत्र पात स्पष्ट पात मध्यमपातः अपि दर्शनीय, मध्यम ग्रह अपि दर्शनीय। यदि चन्द्रस्य पातः स्वीक्रियते तदा चन्द्रस्य एव मध्यमा स्थितिः स्वीकरणीया। अनयोः पात ग्रहयोः अन्तरं क्रियते। यदि किमस्ति, यदि ग्रह अपेक्षया ग्रहस्य यथा राशि अंश कला विकलादिमानम् अस्माभिः प्राप्तं, ततः न्यूनं यदि पातस्य मानमस्ति, षड्भान्तरे न्यूनमस्ति, तदा क्रांतिवित्तात् विमण्डलम् उत्तरे भवति, उत्तरविक्षेपः अस्ति इति उद्घोष्यते। एवमेव ग्रहबिम्बं क्रांतिवृत्तबिन्दोः विक्षेपतुल्य उत्तरतो भवति। यदा राहु ग्रह अपेक्षया अधिकः, अर्थात मध्यम ग्रह न्यूनम, राहु वा पातः अधिकं स्यात्, राश्यादिमानं षड्भान्तरे, तदा क्रांतिवित्तात् विमण्डल स्थानं विक्षेपतुल्य दक्षिणतो भवतः इत्यनेन प्रकारेण दक्षिणोत्तरं दक्षिणे भवति ग्रहस्थानं, वा उत्तरे दक्षिणे विक्षेपः भवति, वा उत्तरे विक्षेपः भवति, इत्यस्य ज्ञानं भवति। क्रान्त्यन्तबिन्दोः ग्रहबिम्बं विक्षेपतुल्यं दक्षिणतो भवति इति युक्तियुक्तम्। अत्र केवल मध्यमपातः यथा अस्माभिः साधितः, मध्यमचन्द्रः यत्र अस्माभिः साधितः, तदा तयोः अन्तरं कर्तव्यम्। तदा दर्शनीयं मध्यमग्रहस्य पराक् षड्राशिषु यदि पातः स्यात्, तदा उत्तरदिशि चन्द्रः क्रांतिवित्तात् उत्तरदिशि, यदि भौमः अस्ति भौम उत्तरदिशि, यदि मध्यमग्रहात् पातः अधिकः स्यात्, तदा दक्षिणे तस्य स्थितिः। अनेन प्रकारेण पातस्य ज्ञानम् अस्माभिः क्रियते, पातद्वारा विक्षेपस्य ज्ञानम् अस्माभिः क्रियते। पात बहु आवश्यकं वर्तते। पातस्य आधारेण शरः भवति, शरस्य ज्ञानेनैव ग्रहणे अस्माभिः
ग्रहणे पारंगता चरस्य ज्ञानेनैव भवति। अतः ग्रहाणां पूर्वापरागति शीघ्रोच्च मंदोच्च द्वारा, ग्रहाणां दक्षिणोत्तरागति पातद्वारा भवति। एतावत् पर्यन्तं पातस्य प्रभावः अपि दृष्टः, शीघ्रोच्च मंदोच्चस्य प्रभावः अपि दृष्टः। अत्रैव एतस्मिन् विषये विरम्यते। हरि ओम्। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। सर्वेभ्यो नमो नमः। श्वः मिलामः।